गणपतिगुं मवामहे कविं कवीनाम् उपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः श्रीदसाधनम् ॐ महागणपतये नमः। भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टुवागुंसस्तनूभिः व्यसेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः। गुरुब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। ओम ज्योतिष्मते स्वादायामि ज्योतिष्कृतं वादा ज्योतिर्विदं स्वादायामि वास्मदीं स्वादायामि ज्योतिर्दीं स्वादायामि मङ्गला भवन्तीं स्वादायामि दीप्यमानान् स्वादायामि यजस्रान् स्वादायामि बृहज्ज्योतिषं स्वादायामि बोधयन्तीं स्वादायामि जाग्रतीं स्वादायामि। ओम दीपस्वरूपिण्यै नमः मंगलदेवतायै नमो नमः। ತುಂಬಾ ಸಂತೋಷ. ಹ್ಯಾಪಿ ಯುಗಾದಿ ಫಾರ್ ಯುಗಾದಿ ಶುಭಾಶಯಗಳು.